पृतोस्तु नप्ता भृतुधर्मकर्मटः प्राचीनबर्हे युवतौषधद्रुतौ प्रचेतसो नाम सुचेतसः सुतान् अजीजनत्वत्करुणाङ्कुरानिव पितुः शुश्रूषा निरतस्य शासनात् भवत्तपस्याभिरता दशाभिते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरं तथा भवत्तीर्थमिदं समागतो भवो भवत्सेवकदर्शनादृतः प्रकाशमासाद्य पुरप्रचेतसा उपादिशद्भक्ततमस्तवस्तवं स्तवं जपन्तस्तममी जलान्तरे भवन्तमाशे विशदायुतं समाह भवः सुखास्वादरसादमीश्वियान् बभूव कालो ध्रुववन्न शीघ्रता तपोभिरेषाम् अतिमात्रवर्धिभिः स यज्ञहिंसा निरतोऽपि पावितः पितापि तेषां गृहयातनारदप्रदर्शितात्मा भवतात्मतां ययो कृपाबलेनैव पुरप्रचेतसा प्रकाशमागापदगेन्द्रवाहनः विराजिचक्रादिवरायुधांशुभिः भुजाभिरष्टाभिरुदञ्चितत्युदिः प्रचेतसां तावदया च तामपि त्वमेव कारुण्यभरात्वरानदाः भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तया रमध्वं दशलक्षवत्सरीं सुतोऽसु दक्षो ननु तत्क्षणाच्च मां प्रयास्यतेति न्यगदो मुदैवतान् तदश्च ते भूतलरोधिनस्तरून् क्रुधा दहन्तो द्रुहिणेन वारिताः द्रुमैश्च दत्तां तनयाम् अवाप्यतां त्वदुक्तकालं सुखिनोभिरेमिरे अवाप्य दक्षं ससुतं कृधाध्वराः प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तदा विदः त्वमीश वातालयनाथ पाहि मां सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।